नवचम्पकपुष्पाभनासा दण्डविराजिता। ताराकान्तितिरस्कारि नासाभरणभूषिता। कदम्बमञ्जरी क्लुप्तकर्णपूर्णमनोहरा। ताटङ्कयुगलीभूततपनोडुपमण्डला। पद्मरागशिलादर्श परिभाविकपोलभूः। नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा। शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला। कर्पूरवीटिकामोद समाकर्षद्दिगन्तरा। निजसल्लापमाधुर्य विनिर्भर्त्सित कच्छपी। मन्दस्मितप्रभापूरमज्जत्कामेश मानसा। अनाकलित सादृश्य चुबुकश्रीविराजिता। कामेश बद्ध माङ्गल्य सूत्रशोभित कन्धरा। कनकाङ्गद केयूर कमनीय भुजान्विता। रत्नग्रैवेय चिन्ताकलोल मुक्ता फलान्विता। कामेश्वर प्रेम रत्न मणि प्रतिपणस्तनी। नाभ्यालवाल रोमाणि लता फलकुचद्वयी। लक्ष्य रोमलता धारता समुन्नेय मध्यमा। स्तनभारदळन्मध्य पट्टबन्धवणित्रया। अरुणारुण कौसुम्भ वस्त्र भास्वत्कटीतटी। रत्न किङ्किणि।